नमः श्री गंगादेवी गन्धमाल्यपुष्पे स्वाहा नमः श्री गंगादेवीभ्यो नमः श्री गंगादेवी नमः आवाहन ओम संस्थापन शनिरोधनं ओम सकलीकलनं ओम नमः हृदय नमः श्री श्री शिखा बहुशत कवचाय हुम नेत्राय वे नमः येषु नमः श्री गंगादेवीभ्यो नमः समर्पयामि। गंगादेवी दशमुद्राय भ्यो नमः येषु नमः गंगामाताभ्यो समर्पयामि। ओम वरुणाय भ्यो नमः वरुणाय वरुणाय भ ओम वरुणाय भ्यो नमः वरुणाय भ ओम नमः सर्वमाभयामि अत्रागच्छ इहागच्छ इयतिष्ठति अत्राधिष्ठान पूजाभुवन नमः श्री ओम स वरुणाय भ्यो नमः अभयामि अत्रागच्छ इहागच्छ इयतिष्ठति अत्राधिष्ठान पूजाभुवन नमः विनियो नमः समर्पयामि नमः श्री येषु गन्धं समर्पयामि। येषु वरुणाय स्तंभ नमः वरुणाय ऋतुस्तंभ नमः वरुणाय भ्यासनभ्यो नमः श्री वरुणाय भ्यो नमः श्री पादासनभ्यो नमः वरुणाय भ्यो नमः श्री पादासनभ्यो नमः वरुणाय पादासनभ्यो नमः। येषु वरुणाय पाद्य हरिजन समर्पयामि। वरुणाय भ्यो नमः वरुणाय नमः पाद्य हरिजन समर्पयामि। आउ टिके वरुणाय नमः पाद्य। ओ।